ङ्कारपुरीरं सिंहासनस्थम् पदाम् भोजते जस्फुरदिक्प्रदेशम् विधीन्द्रादिदेवैः सदा सूयमानं विधीन्द्रादि समाधिस्थमूर्तिं समाधिस्थमूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् शङ्खचक्रादिविर्भाविताङ्गम् ना चिरानन्दसंलक्ष्य नाट्यस्वरूपम् चिरानन्द यमाद्यष्टभेदाङ्गयोगप्रवीणं यमाद्यष्टभेदाङ्गयोगप्रवीणं समाधिस्थमूर्तिम् समाधिस्थमूर्तिं भज ज्ञानदेवं समाधिस्थमूर्तिं भज ज्ञानदेवम् लायस्य वक्त्राच्छुतिम् पाठयन्तम् प्रतिष्ठानपुर्या सुधी सङ्गसेव्यम् चतुर्वेदतन्त्रेतिहासादिपूर्णम् चतुर्वेदतन्त्रेतिहासादिपूर्णं समाधिस्थमूर्तिं समाधिस्थमूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् े भजे ज्ञानदेवम् सदा पण्ढरीनाथ पादाब्जभृङ्गम् निवृत्तेश्वरानुग्रहात् प्राप्तत्त्वम् महेन्द्रायणि तीरभूमौ भूमौ वसन्तं महेन्द्रायणी तीरभूमौ वसन्तं समाधिस्थमूर्तिं समाधिस्थमूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् भत् सुसंवादभूतो ऋगीतार्थबोधाय ज्ञानेश्वरी वै कृतिर्निर्मितायेन च प्राकृतोक्त्या कृतिर्निर्मितायेन च प्राकृतो समाधिस्थमूर्तिं समाधिस्थमूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम्